सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम्। उतामृतत्वस्येषा नो यदन्नेनातिरोहति। एतावानस्य महिमातोऽज्यायांश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहाभवत्पुनः। ततो विश्वं व्यक्रामत्साशनानशने अभि। तस्माद्विराळजायत विराजो अधिपूरुषः। स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः। यत्पुरुषेण हविषा देवा यज्ञमतन्वत। वसन्तो अस्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः। तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः। तेन देवा अयजन्त साध्या ऋषयश्च ये। तस्माद्यज्ञात् सर्वहुतः संहृतं वृषदाज्यम्। पशून्तांश्चक्रे वायव्यानारण्यान् ग्राम्याश्च ये। तस्माद्यज्ञात् सर्वहुत ऋचः सामानि जज्ञिरे। छन्दांसि जज्ञिरे तस्माद्यजुस्तस्मादजायत। तस्मादश्वा अजायन्त ये केचो भयादतः। गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः। यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन्। मुखं किमस्य कौ बाहू का ऊरूपादा उच्येते। ब्राह्मणोऽस्य मुखमासीद्बाहूराजन्यः कृतः। ऊरू तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत। पद्भ्यां भूमिर्दिशश्रोत्रात्तथा लोकां अकल्पयन्। सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः। देवा यद्यज्ञन्तन्वाना अबध्नन् पुरुषं पशुम्। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्। ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ। ॐ स्वादिष्ठया मदिष्ठया पवस्व सोमधारया इन्द्राय पातवे सुतः रक्षोहा विश्वचर्षणिर्भियो निमयो हतम्। द्रुणासधस्थमासदत् वरिवोधातमो भवमंहिष्ठो वृत्रहन्तमः पर्षिराधो मघोनाम् अभ्यर्षमहानाम् देवानाम् वीतिमन्धसा अभिवाजमुतश्रवः त्वामच्छाचरामसि तदिदर्थम् दिवे दिवे इन्दो त्वेन आशसः पुनाति ते परिश्रुतं सोमं सूर्यस्य दुहिता वारेण शश्वतातना तमीमण्वीः समर्य आगृह्णन्ति योषणो दश स्वसारः पार्ये दिवि तमीं हिन्वन्त्यग्रुवो धमन्ति बाकुरन्धृतिम् त्रिधातु वारणं मधु अभीममग्न्या उत श्रीणन्ति धेनवः शिशुम् स्तोममिन्द्राय पातवे अस्येदिन्द्रो मदेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघा च मोहते पवस्वदेव वीरति पवित्रं सोमरंह्या इन्द्रमिन्दो वृषाविशा आवच्यस्वमहिप्सरो वृषेन्दोद्युम्नवत्तमः आयोनिन्धर्णसिः सदः अधुक्षतप्रियं मधुधारासुतस्य वेधसः अपोवसिष्टसुक्रतुः महान्तं त्वामहीरन्वापो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे समुद्रो अप्सु मामृजे विष्टम्भो धरुणो दिवः सोमः पवित्रे अस्मयुः अचिक्रदद्वृषा हरिर्महान् मित्रो न दर्शतः तं सूर्येण रोचते गिरस्त इन्द ओजसामरमृज्यन्ते अपस्युवः याभिर्मदाय शुम्भसे तन्त्वामदाय घृष्वय उलोककृत्नुमीमहे तव प्रशस्तयो महीः अस्मभ्यमिन्दविन्द्रयुर्मध्वः पवस्वधारया पर्जन्यो वृष्टिमाँ इव गोषा इन्दो नृषा अस्य श्वसा वाजसा उत आत्मा यज्ञस्य पूर्व्यः एष देवो अमर्त्यः पर्णवीरिव दीयति अभिद्रोणान्यासदम् एष देवो विपाकृतो तिह्वरांसि धावति पवमानो अदाभ्यः एष देवो विपन्युभिः पवमान ऋतायुभिः हरिर्वाजाय मृज्यते एष विश्वानिवार्या शूरो यन्निवसत्वभिः पवमानस्य शासति एष देवो रथर्यति पवमानो दशस्यति आविष्कृणोति वग्वनुम् एष विप्रैरभिष्टुतोपो देवो विगाहते दधद्रत्नानि दाशुषे एष दिवं विधावति तिरोरजांसि धारया पवमानः कनिक्रदत् एष दिवं व्यासरत्तिरोरजांस्य स्पृतः पवमानस्वध्वरः एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिः पवित्रे अर्षति एष उस्य पुरुव्रतो जज्ञानो जनयन्निषः धारया पवते सुतः सना च सोमजेषि च पवमानमहिश्रवः अथा नोवस्य संस्कृधि सना ज्योतिः सना स्वा अर्विश्वा च सोमसौभगा अथा नोवस्य संस्कृधि सना दक्षमुतक्रतुमुप सोममृधो जहि अथा नोवस्य संस्कृधि पवीतारः पुनीतन सोममिन्द्राय पातवे अथा नोवस्य संस्कृधि त्वं सूर्येण आभज तव क्रत्वा तवोतिभिः अथा नोवस्य संस्कृधि तव क्रत्वा तवोतिभिर्जोक्पश्येम सूर्यम् अथा नोवस्य संस्कृधि अभ्यर्षस्वायुध सोमद्विबर्हसं रयिम् अथा नोवस्य संस्कृधि अभ्या अर्षानपच्युतो रयिं समत्सु सासहिः अथा नोवस्य संस्कृधि त्वां यज्ञैरवीवृधन् पवमानविधर्मणि अथा नोवस्य संस्कृधि रयिन्नश्चित्रमश्विनमिन्दो विश्वायुमाभरा अथा नोवस्य संस्कृधि समिद्धो विश्वतस्पतिः पवमानो विराजति प्रीणन् वृषा कनिक्रदत् तनूनपात् पवमानशृङ्गे शिशानो अर्षति अन्तरिक्षेण रारजत् ईळेन्यः पवमानो रयिर्विराजति द्युमान् मधोर्धाराभिरोजसा बर्हिः प्राचीनमोजसा पवमानस्तृणन् हरिः देवेषु देव ईयते उदातैर्जिहते बृहद्वारो देवीर्हिरण्ययीः पवमानेन सुष्टुताः सुशिल्पे बृहती मही पवमानो वृषण्यति नक्तोषासा न दर्शते उभा देवा नृचक्षसा होतारादैव्याहुवे पवमान इन्द्रो वृषा भारती पवमानस्य सरस्वतीळामही इमन्नो यज्ञमागमन्तिस्रो देवी सुपेशसः त्वष्टारमग्रजाङ्गोपां पुरो यावानमाहुवे इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः वनस्पतिं पवमानमध्वासमङ्धिधारया। सहस्रवल्शं हरितं भ्राजमानं हिरण्ययं विश्वे देवा स्वाहा कृतिं पवमानस्यागता वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषसः मन्द्रया सोमधारया वृषा पवस्वदेवयुः अव्यो वारेष्वस्मयुः अभित्यं मद्यं मदमिन्दविन्द्र इति क्षरा अभिवाजिनो अर्वतः अभित्यं पूर्व्यं मदं सुवानो अर्ष पवित्र आ अभिवाजमुतश्रवः अनुद्रप्सास इन्दव आपो न प्रवता सरन् पुनाना इन्द्रमाशता यमत्यमिव वाजिनं मृजन्ति योषणो दशा वने क्रीळन्तमत्यविं तङ्गोभिर्वृषणं रसं मदाय देववीतये सुतम्भराय संसृजा देवो देवाय धारयेन्द्राय पवते सुतः पयो यदस्य पीपयद् आत्मा यज्ञस्य रंह्या सुष्वाणः पवते सुतः प्रत्नन्निपाति काव्यम् एवा पुनान इन्द्रयुर्मदम् अधिष्ठवीतये गुहाचिद्दधिषे गिरः असृग्रमिन्दवः पथा धर्मन्नृतस्य सुश्रियः विदाना अस्य योजनम् प्रधारामध्वो अग्र्यो महीरपो विगाहते हविर्हविषुवन्द्यः प्रयुजो वाचो अग्र्यो वृषावचक्रदध्वने सद्माभिसत्यो अध्वरः परियत्काव्या कविर्नृम्णावसानो अर्षति स्वर्वाजीशिषासति पवमानो अभिस्पृधो विशो राजेव सीदति यदि मृण्वन्ति वेधसः अव्यो वारे परिप्रियो हरिर्वनेषु सीदति रेभो वनुष्यते मती स वायुमिन्द्रमश्विना साकं मदेन गच्छति रणायो अस्य धर्मभिः आमित्रावरुणाभगं मध्वः पवन्त ऊर्मयः विदाना अस्य शक्मभिः अस्मभ्यं रोदसी रयिं मध्वो वाजस्य सातये श्रवो वसूनि सञ्जितम् एते सोमा अभिप्रियमिन्द्रस्य काममक्षरन् वर्धन्तो अस्य वीर्यम् पुनानासश्च मूषदो गच्छन्तो वायुमश्विना तेनो धान्तु सुवीर्यम् इन्द्रस्य सोमराधसे पुनानो हार्दिचोदया ऋतस्य योनिमासदम् मृजन्ति त्वादशक्षिपो हिन्वन्ति सप्तधीतयः अनुविप्रा अमादिषुः देवेभ्यस्त्वामदायकं सृजानमतिमेष्यः सङ्गोभिर्वासयामसि पुनानः कलशेष्वावस्त्राण्यरुषो हरिः परिगव्यान्यव्यत मघो न आपवस्वनो जहि विश्वा अपद्विषः इन्दो सखायमाविश वृष्टिं दिवः परिस्रवद्युम्नं पृथिव्या अधि सहो नः सोमपृत्सुधाः नृचक्षसन्वा वयमिन्द्रपीतं स्वर्विदम् भक्षीमहि प्रजामिषम् परिप्रिया दिवः कविर्वयांसि नप्त्योर्हितः सुवानो याति कविक्रतुः प्रप्रक्षयाय पन्यसे जनाय जुष्टो अद्रुहे वीत्यर्षचनिष्ठया स सूनुर्मातरा शुचिर्जातो जाते अरोचयत् महान्महीर्तावृधा स सप्तधीतिभिर्हितो नद्यो अजिन्वदद्रुहः या एकमक्षिवा वृधुः ता अभिसन्तमस्तृतं महे युवानमादधुः इन्दुमिन्द्र तव व्रते अभिवह्निरमर्त्यः सप्त पश्यति वा बहिः कृविर्देवीरतर्पयत् अवाकल्पेषु नः पुमस्तमांसि सोमयोध्या तानि पुनान जङ्घनः नूनव्यसे नवीयसे सूक्ताय साधया पथः रत्नवद्रोचयारुचः पवमानमहिश्रवोगामश्वं राशिवीरवत् तना मेधां सना स्वाहा प्रस्वानासोरथा इवार्वन्तो न श्रवस्यवः सोमासो राये अक्रमुः हिन्वानासोरथा इव दधन्विरेगभस्त्योः भरासः कारिणामिव राजानो न प्रशस्तिभिः सोमासो गोभिरञ्जते यज्ञो न सप्तधातृभिः परिसुवानास इन्दवो मदाय बर्हणा गिरा सुता अर्षन्ति धारया आपानासो विवस्वतो जनन्द उषसो भगम् सूरा अण्वं वितन्वते अपद्वारामतीनां प्रत्ना ऋण्वन्ति कारवः वृष्णो हरस आयवः समीचीनास आसते होतारः सप्तजामयः पदमेकस्य पिप्रतः नाभानाभिन्न आददे चक्षुश्चित्सूर्ये स च कवेरपत्यमादुहे अभिप्रिया दिवस्पदमध्वर्युभिर्गुहाहितम् सूरः पश्यति चक्षसा उपास्मै गायता नरः पवमानायेन्दवे अभिदेवां इयक्षते अभिते मधुनापयोधर्वाणो अशिश्रयुः देवं देवाय देवयु स नः पवस्व शङ्गवे सञ्जनाय समर्वते सम्राजन्नोषधीभ्यः। अभ्रवेणुस्वतवसेरुणाय दिविस्पृशे सोमाय गाथमर्चता हस्तच्युतेभिरद्रिभिः सुतं सोमं पुनीतना मधावाधावता मधु नमसेदुपसीदत दध्नेदभिश्रीणीतना इन्दुमिन्द्रे दधातना अमित्रः विचर्षणिः पवस्व सोमशङ्गवे देवेभ्यो अनुकामकृत इन्द्राय सोमपातवे मदाय परिषिच्यसे मनश्चिन्मनसस्पतिः पवमानसुवीर्यं रयिं सोमरिरीहिनः इन्दविन्द्रेण नो युजा सोमा असृग्रमिन्दवः सुता ऋतस्य सादने इन्द्राय मधुमत्तमाः अभिविप्रा अनूषत गावो वत्सन्न मातरः इन्द्रं सोमस्य पीतये मदच्युत्क्षेति सादने सिन्धोरूर्मा विपश्चित् सोमो गौरी अधिश्रितः दिवो नाभा विचक्षणो व्योवारे महीयते सोमो यः सुक्रतुः कविः यः सोमः कलशेष्वाम् अन्तः पवित्र आहितः तमिन्दुः परिषस्वजे प्रवाचमिन्दुरिष्यति समुद्रस्याधिविष्टपि जिन्वन्कोशम् मधुश्च्युतम् नित्यस्तोत्रो वनस्पतिर्धीनामन्तः स वरदुघः हिन्वानो मानुषा युगा अभिप्रिया दिवस्पदा सोमो हिन्वानो अर्षति विप्रस्य धारया कविः आपवमानधारय रयिं सहस्रवर्चसम् अस्मे इन्दो स्वाभुवम्। ॐ ॐ सोमः पुनानो अर्षति सहस्रधारो अत्यविः वायोरिन्द्रस्य निष्कृतम् पवमानमवस्य वो विप्रमभिप्रगायत सुष्वाणम् देववीतये पवन्ते वाजसातये सोमाः सहस्रपाजसः गृणाना देववीतये उत नो वाजसातये पवस्व बृहतीरिषः द्युमदिन्दो सुवीर्यम् तेन सहस्रिणं रयिं पवन्तामा सुवीर्यम् सुवाना देवास इन्दवः अत्याहियानान हेतृभिरसृग्रं वाजसातये विवारमव्यमाशवः वाश्रा अर्षन्तीन्दवोऽभिवत्सन्नधेनवः दधन्विरेगभस्त्योः जुष्ट इन्द्राय मत्सरः पवमानकनिक्रदत् विश्वा अपद्विषो जहि अपघ्नन्तो अरावणः पवमानाः स्वरदृशः यो नावृतस्य सीदत परिप्राशिष्यदत्कविः सिन्धोरूर्मावधिश्रितः कारं बिभ्रत्पुरुस्पृहम् गिरायदीसबन्धवः पञ्चव्राता अपस्यवः परिष्कृण्वन्ति धर्णसिम् आदस्य शुष्मिणो रसे विश्वे देवा अमत्सदा यदि गोभिर्वसायते निरिणानो विधावति जहच्छर्याणि तान् वा अत्रा सञ्जिघ्रते युजा नप्तीभ्रियो विवस्वतः शुभ्रो नमामृजे युवा गाः कृण्वानो न निर्णिजम् अतिश्रितीतिरश्चता गव्याजिगात्यण्व्या वग्नुमियर्तियं विदे अभिक्षिपः समग्मतमर्जयन्तीरिषस्पतिम् पृष्ठा गृह्णत वाजिनः परिदिव्यानि मर्मृशद्विश्वानि सोमपार्थिवा वसूनि याह्यस्मयुः एष धिया यात्यण्व्याशूरो रथेभिराशुभिः गच्छन्निन्द्रस्य निष्कृतम् एष पुरूधियायते बृहते देवतातये यत्रामृता सासते एष हितो विनीयतेऽन्तः शुभ्रावता पथा यदि तुञ्जन्ति भूर्णयः एष शृङ्गाणि दोधुवच्छिशीते यूथ्यो वृषा नृम्णा दधान ओजसा एष रुक्मिभिरीयते वाजी शुभ्रेभिरंशुभिः पतिः सिन्धूनां भवन् रेषवसूनि पिब्दना परुषाय युवाम् अति अवसादेषु गच्छति एतं मृजन्ति मर्ज्यमुपद्रोणेष्वायवः प्रचक्राणं महीरिषः एतमुत्यन्दशक्षिपो मृजन्ति सप्तधीतयः स्वायुधं मदिन्तमं प्रते सोतार ओण्यो ओरसम्मदाय घृष्वये सर्गो न तक्त्येतशः क्रत्वा दक्षस्य रथ्यमपोवसानमन्धसा गोषामण्वेषु सश्चिमा अनप्तमप्सु दुष्टरं सोमं पवित्र आसृजा पुनीहीन्द्राय पातवे प्रपुनानस्य चेतसा सोमः पवित्रे अर्षति क्रत्वा आसधस्थमासदत् प्रत्वा नमोभिरिन्दव इन्द्र सोमा असृक्षता महे भराय कारिणः पुनानो रूपे अव्यये विश्वा अर्षन्नभिश्रियः चूरो न गोषु तिष्ठति दिवो न सानुपिप्युषी धारा सुतस्य वेधसः वृथा पवित्रे अर्षति त्वं सोमविपश्चितन्दना पुनान आयुषु अव्योवारं विधावसि। प्रनिम्नेनेव सिन्धवो घ्नन्तो वृत्राणि भूर्णयः सोमा असृग्रमाशवः अभिसुवानास इन्दवो वृष्टयः पृथिवीमिव इन्द्रं सोमासो अक्षरन् अत्योर्मिर्मत्सरो मदः सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवयुः आकलशेषु धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु वर्धते अतित्री सोमरोचनारोहन्नभ्राजसे दिवम् कृष्णन् सूर्यन्न चोदयः अभिविप्रा अनूषतमूर्धन्यज्ञस्य कारवः दधानाश्चक्षसि प्रियम् तमुत्वा वाजिनन्नरोधीभिर्विप्रा अवस्यवः मृजन्ति देवतातये मधोर्धारामनुक्षरतीव्रः सधस्थमासदः चारुरऋताय पीतये परिसुवानो गिरिष्ठाः पवित्रे सोमो अक्षाः मदेषु सर्वधा असि त्वं विप्रस्त्वं कविर्मधुप्रजातमन्धसः मदेषु सर्वधा असि तव विश्वे सजोषसो देवासः पीतिमासदा मदेषु सर्वधा असि आयो विश्वानिवार्यावसूनि हस्तयोर्दधे मदेषु सर्वधा असि य इमे रोदसी मही सम्मातरेव दोहते मदेषु सर्वधा असि परियो रोदसी उभे सद्यो वाजेभिरर्षति मदेषु सर्वधा असि सशुष्मी कलशेष्वा पुनानो अचिक्रदत् मदेषु सर्वधा असि यत्सोमचित्रमुख्यं दिव्यं पार्थिवं वसु तन्नः पुनान आभर युवं हि स्थस्वर्पति इन्द्रश्च सोमगोपती ईशानापिप्यतन्धियः वृषा पुनान आयुषुस्तनयन्नधिबर्हिषि हरिः सन्यो निमासदत् अवावशन्तधीतयो वृषभस्याधिरेतसि सूनोर्वत्सस्य मातरः कुविद्वृषण्यन्तीभ्यः पुनानो गर्भमादधत् याः शुक्रं दुहते पयः उपशिक्षापतस्थुषो भियसमाधेहि शत्रुषु पवमानविदारयिं निशत्रोः सोमवृष्ण्यन्निशुष्मन्निवयस्तिरा दूरे वा सतो अन्ति वा प्रकविर्देववीतये व्योवारेभिरर्षति साह्वान् विश्वा अभिस्पृधः सहिष्मा जरितृभ्य आवाजङ्गोमन्तमिन्वति पवमानः सहस्रिणम् परिविश्वानि चेतसा मृशसे पवसे मती सनः सोमश्रवो विदः अभ्यर्ष बृहद्यशो मघवद्भ्यो ध्रुवं रयिं इषं स्तोतृभ्य आभर त्वं राजेव सुव्रतो गिरः सोमा विवेशिथ पुनानो वह्ने अद्भुत सवह्निरप्सु दुष्टरो मृज्यमानो गभस्त्योः सोमश्चमूषु सीदति क्रीळुर्मखो नमो हयुः पवित्रं सोमगच्छसि ददत्स्तोत्रे सुवीर्यम् एते धावन्तीन्दवः सोमा इन्द्राय घृष्वयः मच्छरासस्वर्विदः प्रवृण्वन्तो अभियुजः सुष्वये वरिवो विदः स्वयं स्तोत्रे वयस्कृतः वृथा क्रीळन्त इन्दवः सधस्थमभ्येकमित् सिन्धोरूर्मा व्यक्षरन् एते विश्वानिवार्या पवमानास आशता हितान सप्तयोरथे आस्मिन् पिशङ्गमिन्दवो दधातावेनमादिशे यो अस्मभ्यमरावा ऋभुर्नरथ्यन्न वन्दधाताकेतमादिशे शुक्राः पवध्वमर्णसा एत उत्ये अवीव सङ्काष्ठां वाजिनो अक्रत सतः प्रासा विषुर्मतिम्। ॐ एते सोमास आशवो रथा इव प्रवाजिनः सर्गाः सृष्टा अहेषत एते वाता इवोरवः पर्जन्यस्येव वृष्टयः अग्नेरिव भ्रमावृथा एते पूता विपश्चितः सोमासो दध्याशिरः विपाव्यानशुर्धियः एते मृष्टा अमर्त्याः ससर्वांसो न शश्रमुः इयक्षन्दः पथोरजः एते पृष्ठा निरोदसोर्विप्रयन्तो व्यानशुः उतेदमुत्तमं रजः तन्तुन्तन्वानमुत्तममनुप्रवत आशत उतेदमुत्तमाय्यम् त्वं सोमपणिभ्य आवसुगव्यानि धारयः ततन्तन्तुमचिक्रदः सोमा असृग्रमाशवो मधोर्मदस्य धारया अभिविश्वानि काव्या अनुप्रत्नास आयवः पदन्नवीयो अक्रमुः रुचे जनन्त सूर्यम् आपवमाननो भरार्यो अदाशुषोगयम् कृधि प्रजावतीर्षः अभिसोमास आयवः पवन्ते मद्यं मदम् अभिकोशं मधुश्च्युतम् सोमो अर्षति धर्णसिर्दधान इन्द्रियं रसम् सुवीरो अभिशस्तिपाः इन्द्राय सोमपवसे देवेभ्यः सधमाद्यः इन्दो वाजं सिषाससि। अस्य पीत्वा मदानामिन्द्रो वृत्राण्यप्रति जघान जघनच्चनु। प्रसोमासो अधन्विषुः पवमानास इन्दवः श्रीणाना अप्सुमृञ्जत। अभिगावो अधन्विषुरापो न प्रवतायतीः पुनाना इन्द्रमाशत। प्रपवमानधन्वसि सोमेन्द्राय पातवे नृभिर्यतो विनीयसे। त्वं सोमनृमादनः पवस्वजर्षणीसहे सस्निर्यो अनुमाद्यः। इन्दो यदद्रिभिः सुतः पवित्रं परिधावसि अरमिन्द्रस्य धाम्ने। पवस्ववृत्रहन्तमोक्थेभिरनुमाद्यः शुचिः पावको अद्भुतः। शुचिः पावक उच्यते सोमस्सुतस्य मध्वः। देवावीरघशंसः पवस्वदक्षसाधनो देवेभ्यः पीतये हरे। मरुद्भ्यो वायवे मदः पवमानधिया हितोऽभियोनिङ्कनिक्रदत्। धर्मणा वायुमाविश सन्देवैः शोभते वृषा कविर्यो नावधिप्रियः। वृत्रः देववीतमः विश्वारूपाण्या विशन् पुनानो याति हर्यतः। यत्रामृता स आसते अरुषो जनयन् गिरः सोमः पवत आयुषक्। इन्द्रं गच्छन् कविक्रतुः आपवस्वमदिन्दम पवित्रं धारया कवे। अर्कस्य योनिमासदं तममृक्षन्दवाजिनमुपस्थे अदितेरधि विप्रासो अण्व्याधिया तङ्गावो अभ्यनूषत सहस्रधारमक्षितम्। इन्दुं धर्तारमादिवः तं वेधां मेधया ह्यन्पवमानमधिद्यवि धर्णसिंभूरिधायसं। तमह्यन् भुरिजोर्धिया संवसानं विवस्वतः पतिं वाचो अदाभ्यं। तं सा नावधिजामयो हरिं हिन्वञ्चद्रिभिः हर्यतं भूरि चक्षसं। तन्त्वा हिन्वन्ति वेधसः पवमानगिरावृधम् इन्दविन्द्राय मत्सरम्। एष कविरभिष्टुतः पवित्रे अधितोषते पुनानो घ्नन्नपसृधः। एष इन्द्राय वायवे स्वर्जित्परिषिच्यते पवित्रे दक्षसाधनः। एष नृभिर्विनीयते दिवो मूर्धा वृषा सुतः सोमो वनेषु विश्ववित्। एष गव्युरचिक्रदत्पवमानो हिरण्ययुः इन्दुः सत्राजिदस्तृतः। एष सूर्येण हासते पवमानो अधिद्यवि पवित्रे मत्सरो मदः। एष शुष्म्यशिष्यदन्तरिक्षे वृषा हरिः पुनान इन्दुरिन्द्रमा। एष वाजी हितो नृभिर्विश्वविन्मनसस्पतिः अव्यो वारं विधावति। एष पवित्रे अक्षरत्सोमो देवेभ्यः सुतः विश्वाधामान्याविशन्। एष देवस्युभायते धियो नावमर्त्यः वृत्रः देववीतमः। एष वृषा कनिक्रदद्दशभिर्जामिभिर्यतः अभिद्रोणानि धावति। एष सूर्यमरोचयत्पवमानो विचर्षणिः विश्वाधामानि विश्ववित्। एष शुष्म्यदाभ्यः सोमः पुनानो अर्षति देवावीर रघशंसः प्रास्य धारा अक्षरन् वृष्णः सुतस्य ओजसा देवां अनुप्रभूषतः। सप्तिं मृजन्ति वेधसो गृणन्तः कारवो गिरा ज्योतिर्जज्ञानमुक्थ्यम्। सुषः सोमतानि ते पुनानाय प्रभूवसो वरधा समुद्रमुक्थ्यम्। विश्वावसूनि सञ्जयन् पवस्व सोमधारया इनुद्वेषांसि सध्र्यक् रक्षासु नो अररुषस्वनात्समस्य कस्यचित् निदो यत्र मुमुच्महे। एन्दो पार्थिवं रयिं दिव्यं पवस्वधारया द्युमन्तं शुष्ममाभर प्रधारा अस्य शुष्मिणो वृथा पवित्रे अक्षरन् पुनानो वाचमिष्यति। इन्दुर्हि यानः सोतृभिर्मृज्यमानः कनिक्रदत् इयर्ति वग्नुमिन्द्रियम्। आनः शुष्मन् रषाह्यं वीरवन्तं पुरुस्पृहम् पवस्व सोमधारया प्रसोमो अतिधारया पवमानो अशिष्यदत् अभिद्रोणान्यासदम्। अप्सु त्वा मधुमत्तमं हरिं हिन्वञ्चद्रिभिः इन्दविन्द्राय पीतये। सुनोता मधुमत्तमं सोममिन्द्राय वज्रिणे चारुं शरधाय मत्सरम्। प्रसोमासस्वाध्या अः पवमानासो अक्रमुः रयिं गृण्वन्ति चेतनं दिवस्पृथिव्या अधिभवेन्दोद्युम्नवर्धनः भवावाजानां पतिः। तुभ्यं वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महः। आप्यायस्वसमेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गथे। तुभ्यं गावो घृतं वयो बभ्रो दुदुहरे अक्षितं वर्षिष्ठे अधिसानवि। स्वायुधस्य ते सतो भुवनस्य पते वयम् इन्दो सखित्वमुष्मसि। प्र सोमा सोमदच्युतश्रवसेनो मघोनः सुता विदथे अक्रमुः आदीन्त्रितस्य योषणो हरिं हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये आदीं हंसो यथा गणं विश्वस्यावीवशन्मतिम् अत्यो न गोभिरज्यते उभे सोमावचाकशन्मृगो न तक्तो अर्षसि सीदन्नृतस्य योनिमा अभिगावो अनूषतयोषा जारमिव प्रियम् अगन्नाजिं यथा हितम् अस्मे धेहिद्युमद्यशो मघवद्भ्यश्च मह्यञ्च शनिं मेधामुतश्रवः। ॐ प्रसोमासो विपश्चितोपान्नयन्त्यूर्मयः वनानि महिषा इव अभिद्रोणानि बभ्रवः शुक्रा ऋतस्य धारया वाजङ्गोमन्दमक्षरन् सुता इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमा अर्षन्ति विष्णवे तिस्रो वाच उदीरते गावो मिमन्ति धेनवः हरिरेति कनिक्रदत् अभिब्रह्मीरनूषत यह्वीरऋतस्य मातरः मर्मृज्यन्ते दिवः रायः समुद्रांश्चतुरोऽस्मभ्यं सोम विश्वतः आपवस्वसहस्रिणः प्रसुवानो धारयातनेन्दुर्हिन्वानो अर्षति रुजदृढाव्योजसा सुत इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमो अर्षति विष्णवे वृषाणं वृषभिर्यतं शृण्वन्ति सोममद्रिभिः दुहन्ति शक्मनापयः भुवत्त्रितस्य मर्ज्यो भुवदिन्द्राय मत्सरः संरूपैरज्यते हरिः अभीमृतस्य विष्टपन्दुहते पृश्निमातरः चारुप्रियतमं हविः समेन महृता इमा गिरो अर्षन्ति सश्रुतः धेनूर्वाश्रो अवीवसत् आनः पवस्वधारया पवमानरयिं पृथुं यया ज्योतिर्विदासिनः इन्दो समुद्रमेङ्खय पवस्व विश्वमेजया रायो धर्ता न ओजसा त्वया वीरेण वीरवोऽभिष्यामप्रतन्यतः क्षराणो अभिवार्यम् प्रवाजमिन्दुरिष्यति शिषा संवाजसा ऋषिः व्रताविदान आयुधा तङ्गीर्भिर्वाचमेङ्खयं पुनानं वासयामसि सोमञ्जनस्य गोपतिं विश्वो यस्य व्रते जनो दाधारधर्मणस्पतेः पुनानस्य प्रभूवसोः असर्जिरथ्यो यथा पवित्रे चम्वोः सुतः कार्ष्मन् वाजीन्यक्रमीत् सवह्निः सोमजागृविः पवस्वदेव वीरति अभिकोशं मधुश्च्युतं स नो ज्योतींषि पूर्व्यपवमान विरोचया क्रत्वे दक्षाय नो हिनु शुम्भमान ऋतायुभिर्मृज्यमानो गभस्त्योः पवते वारे अव्यये स विश्वादाशुषे वसु सोमो दिव्यानि पार्थिवा पवतामान्तरिक्ष्या आदिवस्पृष्ठमश्वयुर्गव्ययुः सोमरोहसि वीरयुः शवसस्पते स सुतः पीतये वृषा सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवयुः स पवित्रे विचक्षणो हरिरर्षति धर्णसिः अभियोनिङ्कनिक्रदत् स वाजीरोचनादिवः पवमानो विधावति रक्षोहावारमव्ययम् सत्रितस्याधिसान विपवमानो अरोचयत् जामिभिः सूर्यं सह सवृत्रः वृषा सुतो वरिवो विददाभ्यः सोमो वाजमिवासरत् स देवः कविनेषितोऽभिद्रोणानि धावति इन्दुरिन्द्राय मंहना। ॐ प्रसोमासो विपश्चितोपान्नयन्त्यूर्मयः वनानि महिषा इव अभिद्रोणानि बभ्रवः शुक्रा ऋतस्य धारया वाजङ्गोमन्दमक्षरन् सुता इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमा अर्षन्ति विष्णवे तिस्रो वाच उदीरते गावो मिमन्ति धेनवः हरिरेति कनिक्रदत् अभिब्रह्मीरनूषत यह्वीरऋतस्य मातरः मर्मृज्यन्ते दिवः शिशुम् रायः समुद्रांश्चतुरोऽस्मभ्यं सोम विश्वतः आपवस्वसहस्रिणः प्रसुवानो धारयातनेन्दुर्हिन्वानो अर्षति रुजदृढाव्योजसा सुत इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमो अर्षति विष्णवे वृषाणं वृषभिर्यतं शृण्वन्ति सोममद्रिभिः दुहन्ति शक्मनापयः भुवत्त्रितस्य मर्ज्यो भुवदिन्द्राय मत्सरः संरूपैरज्यते हरिः अभीमृतस्य विष्टपन्दुहते पृश्निमातरः चारुप्रियतमं हविः समेन महृता इमा गिरो। अर्षन्ति सश्रुतः धेनूर्वाश्रो अवीवसत् आनः पवस्वधारया पवमानरयिं पृथुं यया ज्योतिर्विदासिनः इन्दो समुद्रमेङ्खय पवस्व विश्वमेजया रायो धर्ता न ओजसा त्वया वीरेण वीरवोऽभिष्यामप्रतन्यतः क्षराणो अभिवार्यम् प्रवाजमिन्दुरिष्यति शिषा सन्वाजसा ऋषिः व्रताविदान आयुधा तङ्गीर्भिर्वाचमेङ्खयं पुनानं वासयामसि सोमञ्जनस्य गोपतिं विश्वो यस्य व्रते जनो दाधारधर्मणस्पतेः पुनानस्य प्रभूवसोः असर्जिरथ्यो यथा पवित्रे चम्वोः सुतः कार्ष्मन्वाजीन्यक्रमीत् सवह्निः सोमजागृविः पवस्वदेव वीरति अभिकोशं मधुश्च्युतं स नो ज्योतींषि पूर्व्यपवमान विरोचया क्रत्वे दक्षाय नो हिनु शुम्भमान ऋतायुभिर्मृज्यमानो गभस्त्योः पवते वारे अव्यये स विश्वादाशुषे वसु सोमो दिव्यानि पार्थिवा पवतामान्तरिक्ष्या आदिवस्पृष्ठमश्वयुर्गव्ययुः सोमरोहसि वीरयुः शवसस्पते स सुतः पीतये वृषा सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवयुः स पवित्रे विचक्षणो हरिरर्षति धर्णसिः अभियोनिङ्कनिक्रदत् स वाजीरोचनादिवः पवमानो विधावति रक्षोहावारमव्ययम् सत्रितस्याधिसानविपवमानो अरोचयत् जामिभिः सूर्यं सह सवृत्रः वृषा सुतो वरिवो विददाभ्यः सोमो वाजमिवासरत् स देवः कविनेषितोऽभिद्रोणानि धावति इन्दुरिन्द्राय मंहना एष उस्य वृषारथो व्योवारेभिरर्षति गच्छन्वाजं सहस्रिणम् एतन्द्रितस्य योषणो हरिं हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये एतन्द्यं हरितो दशमर्मृज्यन्ते अपस्युवः याभिर्मदाय शुम्भते एषस्य मानुषीष्वाश्येनो न विक्षिसीदति गच्छञ्जारो न योषितम् एषस्य मद्योरसो वचष्टे दिवः शिशुः य इन्दुर्वारमाविशद एषस्य पीतये सुतो हरिरर्षति धर्णसिः क्रन्दन्योनिमभिप्रियम् आशुरर्ष बृहन्मते परिप्रियेण धाम्ना यत्र देवा इति ब्रवन् परिष्कृण्वन्ननिष्कृतञ्जनाय यातयन्निषः वृष्टिं दिवः परिस्रवा सुत एति पवित्र आत्विषिन्दधान ओजसा विचक्षाणो विरोचयन् अयं स यो दिवस्परिरघुयामा पवित्र आ सिन्धोरूर्मा व्यक्षरत् आविवासन्परावतो अथो अर्वावतः सुतः इन्द्राय सिच्यते मधु समीचीना अनूषत हरिं हिन्वन्त्यद्रिभिः यो नावृतस्य सीदता पुनानो अक्रमेदभिविश्वामृधो विचर्षणिः शुम्भन्ति विप्रन्धीतिभिः आयो निमरुणोरुहद्गमदिन्द्रं वृषा सुतः ध्रुवे सदसि सीदति नूनो रयिं महामिन्दोऽस्मभ्यं सोम विश्वतः आपवस्व सहस्रिणम् विश्वा सोमपवमानद्युम्नानीन्दवाभर विदाः सहस्रिणीरिषः स नः पुनान आभररयिं स्तोत्रे सुवीर्यम् जरितुर्वर्धया गिरः पुनान इन्दवाभर सोमद्विबर्हसं रयिं वृषन्निन्दो न उक्थ्यम् प्रयेगावो न भूर्णयस्त्वेषा अयासो अक्रमुः घ्नन्तः कृष्णामपत्वचम् सुवितस्य मनामहेति सेतुन्दुराव्यम् साह्वां सोदस्युमव्रतम् शृण्वे वृष्टेरिव स्वनः पवमानस्य शुष्मिणः चरन्ति विद्युतो दिवि आपवस्व महीमिषं गोमदिन्दो हिरण्यवद् अश्वावद्वाजवत्सुतः सपवस्व विजर्षण आमही रोदसी प्रणा उषाः सूर्यो न रश्मिभिः परिणः शर्मयन्त्याधारया सोम विश्वतः सरारसेव विष्टपम् जनयन् रोचना दिवो जनयन्नप्सु सूर्यम् वसानोगा अपो हरिः एष प्रत्नेन मन्मना देवो देवेभ्यस्परि धारया पवते सुतः वावृधानायतूर्वये पवन्ते वाजसातये सोमाः सहस्रपाजसः दुहानः प्रत्नमित्पयः पवित्रे परिषिच्यते क्रन्दन् देवां अजीजनत् अभिविश्वानिवार्याभिदेवां ऋतावृधः सोमः पुनानो अर्षति गोमन्नः सोमवीरवदस्वावद्वाजवत्सुतः पवस्व बृहतीरिषः यो अत्य इव मृज्यते गोभिर्मदाय हर्यतः तङ्गीर्भिर्वासयामसि तन्नो विश्वा अवस्युवो गिरः शुम्भन्ति पूर्वथा। इन्दुमिन्द्राय पीतये। पुनानो याति हर्यतः सोमो गीर्भिः परिष्कृतः विप्रस्य मेध्यातिथेः पवमानविदारयिमस्मभ्यं सोमसुश्रियम् इन्दो सहस्रवर्चसम् इन्दुरत्यो नवाजसृत्कनिक्रन्ति पवित्र आ यदक्षारति देवयुः पवस्ववाजसातये विप्रस्य गृणतो वृधे सोमरास्वसुवीर्यम्। ॐ ॐ प्रण इन्दो महेतन ऊर्मिन्न बिभ्रदर्शसि अभिदेवां अयास्यः मतीजुष्टो धिया हितः सोमो हिन्वे परावती विप्रस्य धारया कविः अयं देवेषु जागृविः सुत एति पवित्र आ सोमो याति विचर्षणिः स नः पवस्ववाजयुश्चक्राणश्चारुमध्वरम् बर्हिष्माम् आविवासति स नो भगाय वायवे विप्रवीरः सदा वृधः सोमो देवेष्वायमत् स नो अद्य वसुत्तये क्रतुविद्गातुवित्तमः वाजञ्जेषिश्रवो बृहत् सपवस्वमदाय कन्द्रचक्षा देववीतये इन्दविन्द्राय पीतये स नो अर्षाभिदूत्या अन्त्वमिन्द्राय तोषसे देवान् सखिभ्य आवरम् उत त्वामरुणं वयं गोभिरैज्मो मदायकम् विनो रायेदुरो वृधि अत्यूपवित्रमक्रमे द्वाजीधुरन्नयामनि इन्दुर्देवेषु पत्यते। समी सखायो अश्वरन्वने क्रीडन्तमत्यविम् इन्दुन्नावा अनूषत तया पवस्वधारया यया पीतो विचक्षसे इन्दो स्तोत्रे सुवीर्यम् असृग्रं देववीतयेत्यासकृत्व्या इव क्षरन्तः पर्वतावृधः परिष्कृता स इन्दवो योषे पवित्र्यावती वायुं सोमा असृक्षता एते सोमा स इन्दवः प्रयस्वन्दश्चमूसुताः इन्द्रं वर्धन्ति कर्मभिः आधावता स्वहस्त्यः शुक्रा गृभ्णीतमन्थिना गोभिश्रीणीतमत्सरं सपवस्वधनञ्जय प्रयन्ताराधसोमः अस्मभ्यं सोमगातुवित् एतं मृजन्ति मर्ज्यं पवमानन्दशक्षिपः इन्द्राय मत्सरं मदम् अया सोमस्सु कृत्यया महश्चिदभ्यवर्धत मन्दान उद्वृषायते कृतानीदस्य कर्त्वा चेतन्ते दस्युतर्हणा ऋणा च धृष्णुश्च यते आत्सोम इन्द्रियो रसो वज्रः सहस्रसा भुवत् उक्थं यदस्य जायते स्वयं कविर्विधर्तरिविप्राय रत्नमिच्छति यदि मर्मृज्यते धियः सिषासतूरयीणां वाजेष्वर्वतामिव भरेषु जिज्ञुषामसि तन्त्वा नृम्णानि बिभ्रतं सधस्थेषु महो दिवः चारुं सुकृत्यये महे संवृक्तधृष्णुमुख्यं महामहिव्रतं मदं शतं पुरोरुरुक्षणिम् अतस्त्वारयिमभिराजानं सुक्रतो दिवः सुपर्णो अव्यथिर्भरद विश्वस्मा इत्स्वरदृशे साधारणं रजस्तुरम् गोपामृतस्य विर्भरत् अधा हिन्वान इन्द्रियञ्ज्यायो महित्वमानशे अभिष्टिकृद्विचर्षणिः पवस्व वृष्टिमासु नोपामूर्मिन् दिवस्परि अयक्ष्मा बृहतीर्षः तया पवस्वधारयाय यागाव इहागमन् जन्यास उपनो गृहम् घृतं पवस्वधारया यज्ञेषु देववीतमः अस्मभ्यं वृष्टिमापव स न ऊर्जेव्या अव्ययं पवित्रं धावधारया देवासशृणवह्निकम् पवमानो अशिष्यदद्रक्षांस्यपजङ्घनत् प्रत्नवद्रोचयनृचः उत्ते शुष्मास ईरते सिन्धोरूर्मेरिवस्वनः वाणस्य चोदया पविम् प्रसवेत उदीरते तिस्रो वाचो मखस्युवः यदव्य एषि सानवि अव्यो वारे परिप्रियं हरिं हिन्वन्त्यद्रिभिः पवमानं मधुश्च्युतम् आपवस्वमदिन्दमपवित्रं धारया कवे अर्कस्य योनिमासदम् सपवस्वमदिन्दमगोभिरञ्जानो अक्तुभिः इन्दविन्द्राय पीतये अध्वर्यो अद्रिभिः सुतं सोमं पवित्र आसृजा पुनीहीन्द्राय पातवे दिवः पीयूषमुत्तमं सोममिन्द्राय वज्रिणे सुनोता मधुमत्तमम् तवत्य इन्दो अन्धसो देवा मधोर्व्यश्नते पवमानस्य मरुतः त्वं हि सोमवर्धयन् सुतो मदाय भूर्णये वृषन् स्तोतारमूतये अभ्यर्षविचक्षणपवित्रं धारया सुतः। अभिवाजमुत श्रवः। परिद्युक्षः सनद्रयिर्भरद्वाजन्नो अन्धसा सुवानो अर्ष पवित्र आ तव प्रत्नेभिरध्वभिरव्यो वारे परिप्रियः सहस्रधारो यात्तना चरुर्नयस्तमीङ्खयेन्दो न दानमीङ्खया वधैर्वधस्नवीङ्खया निशुष्ममिन्दवेषां पुरुहूतजनानां यो अस्माम् आदिदेशति शतं न इन्द ऊतिभिः सहस्रं वाशुचीनां पवस्वमं हयद्रैः उत्ते शुष्मासो अस्थूरक्षो भिन्दन्तो अद्रिवः नुदस्वयाः परिस्पृधः। अयानि जघ्निरोजसारथसङ्गेध्ने हिते स्तवा अबिभ्युषा हृदा अस्य व्रतानि नाधृषे पवमानस्य दूढ्या रुजयस्त्वा प्रतन्यति तं हिन्वन्तिमदच्युतं हरिं नदीषु वाजिनम् इन्दुमिन्द्राय मत्सरम्। अस्य प्रत्नामनुद्युतं शुक्रं दुदुह्रे अहरयः पयः सहस्रसामृषिम्। अयं सूर्य इवोपदृगजं सरांसि धावति सप्तप्रवत आदिवम्। अयं विश्वानि तिष्ठति पुनानो भुवनोपरि सोमो देवो न सूर्यः परिणो देववीतये वाजाम् अर्षसि गोमतः पुनान इन्दविन्द्रयुः। यवं यवन्नो अन्धसा पुष्टं पुष्टं परिस्रव सोमविश्वा च सौभगा इन्दो यथा तवस्तवो यथा ते जातमन्धसः निबर्हिषि प्रिये सदः उत नो गोविदश्ववित्पवस्व सोमान्धसा मक्षोतमेभिरहभिः योजनाति न जीयते हन्ति शत्रुमभीत्या सपवस्व सहस्रजित् परिसोम ऋतं बृहदाशुः पवित्रे अर्षति विघ्नं रक्षांसि देवयुः यत्सोमो वाजमर्षति शतन्धारा अपस्युवः इन्द्रस्य सख्यमाविशन् अभित्वा योषणो दशजारन्न कन्यानूषत मृज्यसे सोमसातये त्वमिन्द्राय विष्णवे स्वादुरिन्दो परिस्रव नॄन् स्तोतॄन् पाह्यंहसः प्रतेधारा असश्चतो दिवो नयन्ति वृष्टयः अच्छावाजं सहस्रिणम् अभिप्रियाणि काव्या विश्वाचक्षाणो अर्षति हरिस्तुञ्जान आयुधा समर्मृजान आयुभिरिभो राजेव सुव्रतः श्येनो न वंसुषीदति स नो विश्वा दिवो वसूतो पृथिव्या अधि पुनान इन्दवाभर तरत्समन्दी धावति धारासुतस्यान्धसः तरत्समन्दी धावति उस्रावेदवसूनां मर्तस्य देव्यवसः तरत्समन्दी धावति ध्वस्रयोः पुरुषन्त्योरा सहस्राणि दद्महे तरत्समन्दी धावति आययोस्त्रिंशतन्तना सहस्राणि च दद्महे तरत्समन्दी धावति पवस्व गोजिदश्वजिद्विश्वजित्सोमरण्यजित् प्रजावद्रत्नमाभर पवस्वाद्भ्यो अदाभ्यः पवस्वौषधीभ्यः पवस्वधिषणाभ्यः त्वं सोमपवमानो विश्वानि दुरितातर कविसीदनि बर्हिषि पवमानस्वर्विदो जायमानो भुवो महान् इन्दो विश्वाम् अभीदसि प्रगायत्रेण गायत पवमानं विचर्षणिम् इन्दुं सहस्रचक्षसं तन्त्वा सहस्रचक्षसमथो सहस्रभर्णसम् अतिवारमपाविषुः अतिवारान् पवमानो अशिष्यदत्कलशाम् अभिधावति इन्द्रस्य हार्द्या विशन् इन्द्रस्य सोमराधसे सम्भवस्व विचर्षणे प्रजावद्रेत आभर। ॐ अयावीती परिस्रवयस्त इन्दो मदेष्वा अवाहन्नवतीर्नवा पुरः सद्य इत्थाधिये दिवो दासाय संवरम् अधत्यन्तुर्वशंयदुम् परिणो अश्वमश्वविद्गोमदिन्दो हिरण्यवत् क्षरा सहस्रिणीर्षः पवमानस्य ते वयं पवित्रमभ्युन्दतः सखित्वमावृणीमहे ये ते पवित्रमूर्मयो भिक्षरन्ति धारया तेभिर्नः सोममरळया स नः पुनान आभररयिं वीरवतीमिषम् ईशानः सोम विश्वतः एतमुत्यन्तचक्षिपो मृजन्ति सिन्धुमातरम् समादित्येभिरक्षता समिन्द्रेणोत वायुना सुत एति पवित्र आ संसूर्यस्य रश्मिभिः स नो भगाय वायवे पूष्णे पवस्व मधुमान् चारुर्मित्रे वरुणे च उच्चाते जातमन्धसो दिविषद्भूम्या ददे उग्रं शर्म महिश्रवः येना विश्वान्यर्य आद्युम्नानि मानुषाणां शिषा सुन्दो वनामहे। स स न इन्द्राय यज्यवे वरुणाय मरुद्भ्यः वरिवो वित्परिस्रव। उपोषु जातमप्तुरङ्गोभिर्भङ्गम् परिष्कृतम् इन्दुन् देवा अयाशिषुः तमिद्वर्धन्तु नो गिरो वत्सं संशिश्वरीरिव य इन्द्रस्य हृदंसनिः अर्षाणः सोमशङ्गवे धुक्षस्व पिप्युषीमिषम् वरधा समुद्रमुख्यम् पवमानो अजीजनद्दिवश्चित्रन्न तन्यतुम् ज्योतिर्वैश्वानरम् बृहद् पवमानस्य ते रसोमदो राजन्नदुच्छुनः विवारमव्यमर्षति पवमानरसस्तव दक्षो विराजति द्युमान् ज्योतिर्विश्वं स्वरदृशे यस्ते मदो वरेण्यस्तेनापवस्वान्धसा देवावीरघशंसः जघ्निर्वृत्रममित्रियं सस्निर्वाजन् दिवे दिवे गोषा उ अश्वसा असि सम्मिश्लो अरुषो भवसूपस्थाभिर्नधेनुभिः सीदञ्छ्येनो न योनिमा सपवस्वया विथेन्द्रं वृत्राय हन्तवे वव्रिवांसं महीरपः सुवीरासो वयन्धनाजयेम सोममीढ्वः पुनानो वर्धनो गिरः त्वोतासस्तवावसास्याम वन्वन्त आमुरः सोमौ व्रतेषु जागृहि अपघ्नन् पवते मृधोपसोमो अरावणः गच्छन्निन्द्रस्य निष्कृतम् महो नो राय आभरपवमान जही मृधः राश्वेन्दो वीरवद्यशः नत्वा शतं च न हृतो राधोदिच्छन्तमामिनन् यत्पुनानो मखस्य से पवस्वेन्दो वृषा सुतः कृधीनो यशसो जने विश्वा अपद्विषो जहि अस्य ते सख्ये वयन्दवेन्दोद्युम्न उत्तमे सा सह्यामप्रतन्यतः या ते भीमान्यायुधा तिग्मानि सन्ति धूर्वणे रक्षा समस्य नो निदः एते असृग्रमिन्दवस्तिरः पवित्रमाशवः विश्वान्यभिसौभगा विघ्नन्तो दुरिता पुरुसुगातोकाय वाजिनः तना कृण्वन्तो अर्वते कृण्वन्तो वरिवोगवेभ्यर्षन्ति सुष्टुतिम् इळामस्मभ्यं संयतम् असाव्यंशुर्मदायाप्सु दक्षो गिरिष्ठाः श्येनो नयो निमासदत् शुभ्रमन्धो देववातमप्सु धूतो नृभिः स्तुतः स्वदन्ति गावः पयोभिः आदीमश्वन्नहेतारोषूषुमन्नमृताय मध्वोरसं सधमादे यास्ते धारा मधुस्तुतोऽसृग्रमिन्द ऊतये ताभिः पवित्रमासदः सो अर्षेन्द्राय पीतये तिरोरोमाण्यव्यया सीदन्यो नावनेष्वा त्वमिन्दो परिस्रवस्वादिष्ठो अङ्गिरोभ्यः वरिवो विद्घृतं पयः अयं विचर्षणिर्हितः पवमानः सचेतति हिन्वार आप्यं बृहत् एष वृषा वृषव्रतः पवमानो अशस्तिः करद्वसूनि दाशुषे आपवस्व सहस्रिणं रयिङ्गोमन्तमश्विनं पुरुश्चन्द्रं पुरुस्पृहम् एषस्य परिषिच्यते मर्मृज्यमान आयुभिः पुरुगायः कविक्रतुः सहस्रोतिशतामघो विमानो रजसः कविः इन्द्राय पवते मदः गिरा जात इह स्तुत इन्दुरिन्द्राय धीयते वीर्यो नावसता विवा पवमानः सुतो नृभिः सोमो वाजमिवासरद चमूषु शक्मनाशनम् तन्त्रिपृष्ठे त्रिबन्धुरे रथे युञ्जन्ति यातवे ऋषीणां सप्तधीतिभिः त्वं सोतारोधनस्पृतमाशुं वाजाय यातवे हरिं हिनोत वाजिनम् आविशन् कलशं सुतो विश्वा अर्षन्नभिश्रियः शूरो न गोषु तिष्ठति आत इन्दो मदायकम्बयो दुहन्त्यायवः देवा देवेभ्यो मधु आनः सोमं पवित्र आसृजता मधुमत्तमम् देवेभ्यो देवश्रुत्तमम् एते सोमा असृक्षतगृणानाश्रवसे महे मदिन्दमस्य धारया अभिगव्यानि वीतये नृम्णा पुनानो अर्षसि सनद्वाजः परिस्रव उत नो गोमतीरिषो विश्वा अर्षपरिष्टुभः गृणानो जमदग्निना पवस्व वाचो अग्रियः सोमचित्राभिरूतिभिः अभिविश्वानि काव्या त्वं समुद्रिया अपोग्र्यो वाच ईरयन् पवस्व विश्वमेजया तुभ्येमा भुवना कवे महिम्ने सोमतस्थिरे तुभ्यमर्षन्ति सिन्धवः प्रते दिवो न वृष्टयो धारायन्त्यसश्चतः अभिशुक्रामुपस्थिरम् इन्द्रायेन्दुं पुनीतनोऽग्रन्दक्षाय साधनम् ईशानं वीतिराधसम् पवमानऋतः कविः सोमः पवित्रमासदत् ददत् स्तोत्रे सुवीर्यम्। ॐ। आपवस्व सहस्रिणं रयिं सोम सुवीर्यम् अस्मे श्रवांसि धारया इषमूर्जं च पिन्वस इन्द्राय मत्सरिन्दमः चमूष्वानिषीदसि सुत इन्द्राय विष्णवे सोमः कलशे अक्षरद मधुमां अस्तु वायवे एते असृग्रमाशवोतिह्वरांसि बभ्रवः सोमा ऋतस्य धारया इन्द्रं वर्धन्तो अप्तुरः कृण्वन्तो विश्वमार्यम् अपघ्नन्तो अरावणः सुता अनुस्वमारजोऽभ्यर्षन्ति बभ्रवः इन्द्रं गच्छन्त इन्दवः अयापवस्वधारया यया सूर्यमरोचयः हिन्वानो मानुषीरपः अयुक्तसूर एतशं पवमानो मनावधि अन्तरिक्षेण यातवे उदत्या हरितो दशसूरो अयुक्तयातवे इन्दुरिन्द्र इति ब्रुवन् परीतो वायवे सुतङ्गिर इन्द्राय मत्सरम् अव्यो वारेषु सिञ्चता पवमानविदारयिमस्मभ्यं सोमदुष्टरम् यो दूणाशो वनुष्यता अभ्यर्षसहस्रिणं रयिङ्गोमन्तमश्विनम् अभिवाजमुतश्रवः सोमो देवो न सूर्यो द्रिभिः पवते सुतः दधानः कलशेरसम् एते धामान्यार्या शुक्रा ऋतस्य धारया वाजङ्गोमन्तमक्षरन् सुता इन्द्राय वज्रिणे सोमासो दध्याशिरः पवित्रमत्यक्षरन् प्रसो ममधुमत्तमो राये अर्ष पवित्र आ मदो यो देववीतमः तमे मृजन्त्याय वो हरिन्नदीषु वाजिनम् इन्दुमिन्द्राय मत्सरम् आपवस्व हिरण्यवदश्वावत्सोमवीरवत् वाजङ्गोमन्तमाभर परिवाजेन वाजयुमव्यो वारेषु सिञ्चत इन्द्राय मधुमत्तमम् कविं मृजन्ति मर्जन्धीभिर्विप्रा अवस्यवः वृषा कनिक्रदर्शति वृषणन्धीभिरप्तुरं सोममृतस्य धारया मती विप्राः समस्वरन् पवस्वदेवायुषगिन्द्रं गच्छतु ते मदः वायुमारोह धर्मणा पवमाननितोषसे रयिं सोमश्रवाय्यम् प्रियः समुद्रमाविशा अपघ्नन् पवसे मृधः क्रतुविच्छोममत्सरः नुदस्वादेव युञ्जनम् पवमाना असृक्षत सोमाः शुक्रास इन्दवः अभिविश्वानि काव्या पवमानास आशवः शुभ्रा असृग्रमिन्दवः घ्नन्तो विश्वा अपद्विषः पवमाना दिवस्पर्यन्तरिक्षादसृक्षत पृथिव्या अधिसानवि पुनानः सोमधारयेन्दो विश्वा अपसृधः जहि रक्षांसि सुक्रतो अपघ्नन् सोमरक्षसोऽभ्यर्षकनिक्रदत् द्युमन्तं शुष्ममुत्तमम् अस्मे वसूनि धारय सोमदिव्यानि पार्थिवा इन्दो विश्वानि वार्या वृषा सोमद्युमां असि वृषा देववृषव्रतः वृषा धर्माणि दधिषे वृष्णस्ते वृष्ण्यंशवो वृषावनं वृषामदः सत्यं वृषन् वृषेदसि अश्वो न चक्रदो वृषा सङ्गा इन्दो समर्वतः विनो राये दुरो वृधि असृक्षत प्रवाजिनो गव्या सोमासो अश्वया शुक्रासो वीरयाशवः शुम्भमाना ऋतायुभिर्मृज्यमानागभस्त्योः पवन्ते वारे अव्यये ते विश्वा दाशुषे वसु सोमा दिव्यानि पार्थिवा पवन्तामान्तरिक्ष्या पवमानस्य विश्ववित्प्रते सर्गा असृक्षद सूर्यस्येव नरश्मयः केतुं कृण्वन् दिवस्परि विश्वारूपाभ्यर्षसि समुद्रः सोमपिन्वसे हिन्वानो वाचमिष्यसि पवमानविधर्मणि अक्रान् देवो न सूर्यः इन्दुः पविष्टचेतनः प्रियः कवीनां मती सृजदश्वं रथीरिव ऊर्मिर्यस्ते पवित्र आदेवावीः पर्यक्षरत् सीदन्नृतस्य योनिमा स नो अर्ष पवित्र आमदो यो देववीतमः इन्दविन्द्राय पीतये इषेपवस्वधारया मृज्यमानो मनीषिभिः इन्दोरुचाभिगाइः पुनानो वरिवस्कृध्यूर्जञ्जनाय गिर्वणः हरे सृजान आशिरम् पुनानो देववीतय इन्द्रस्य याहि निष्कृतम् द्युतानो वाजिभिर्यतः प्रहिन्वानास इन्दवोच्छा समुद्रमाशवः धिया जूता असृक्षत मर्मृजानास आयवो वृथा समुद्रमिन्दवः अग्मन्नृतस्य योनिमा परिणो याह्यस्मयुर्विश्वावसून्योजसा पाहि नः शर्म वीरवत् मिमातिवह्निरेतशः पदं युजान ऋक्वभिः प्रयत्समुद्र आहितः। आयद्योनिं हिरण्ययमाशुरऋतस्य सीदति जहात्यप्रचेतसः। अभिवेना अनूषते यक्षन्ति प्रचेतसः मज्जन्त्यविचेतसः। इन्द्रायेन्दो मरुत्वते पवस्व मधुमत्तमः। ऋतस्य योनिमासदम् तन्त्वा विप्रावचो विदः परिष्कृण्वन्ति वेधसः। सन्त्वा मृजन्त्यायवः रसन्ते मित्रो अर्यमा पिबन्ति वरुणः कवे पवमानस्य मरुतः। त्वं सोमविपश्चितं पुनानो वाचमिष्यसि इन्दो सहस्रभर्णसम् उतो सहस्रभर्णसं वाचं सोममखस्युवम्। पुनान इन्दवाभरा पुनान इन्दवेषां पुरुहूतजनानां प्रियः समुद्रमाविश। दविद्युतत्या परिष्टो भन्त्या कृपा सोमाः शुक्रागवाशिरः। हिन्वानो हेतृभिर्यत आवाजं वाज्यक्रमीत् सीदन्तो वनुषो यथा। ऋधक्सोमस्वस्तये सञ्जग्मानो दिवः कविः स्वसूर्यो दृशे। ॐ ॐ हिन्वन्ति सूरमुस्रयस्वसारो जामयस्पतिं महामिन्दुं महीयुवः। पवमानरुचारुचा देवो देवेभ्यस्परि विश्वावसून्याविश। आपवमानसुष्टुतिं वृष्टिं देवेभ्यो दुवः। इषे पवस्व संयतं वृषाह्यसि भानुनाद्युमन्तं त्वा हवामहे। पवमानस्वाध्यः आपवस्व सुवीर्यं मन्दमानस्वायुधा इहोष्विन्दवागहि। यददिभिः परिषिच्यसे मृज्यमानो गभस्त्योः द्रुणासधस्थमश्नुषे। प्रसोमायव्यश्ववत्पवमानाय गायत महे सहस्रचक्षसे। यस्य वर्णं मधुश्च्युतं हरिं हिन्वञ्जद्रिभिः इन्दुमिन्द्राय पीतये। तस्य ते वाजिनो वयं विश्वाधनानि जिग्युषः सखित्वमावृणीमहे। वृषापवस्वधारया मरुत्वतेजमत्सरः विश्वादधान ओजसा। तन्त्वा धर्तारमोण्यो ओः पवमानस्वरदृशम् हिन्वे वाजेषु वाजनम्। अया चित्तो विपानया हरिः पवस्वधारया युजं वाजेषु चोदया। आन इन्दो महीमिषं पवस्व विश्वदर्शतः अस्मभ्यं सोमगातुवित्। आकलशा अनूषतेन्दो धाराभिरोजसा एन्द्रस्य पीतये विशा। यस्य ते मद्यं रसं तीव्रं दुहन्त्यद्रिभिः सपवस्वाभिमातिः। राजा आमेधाभिरीयते पवमानो मनावधि अन्तरिक्षेण यातवे। आन इन्दोषदग्विनङ्गवां पोषं स्वस्व्यं वहा भगत्विमूतये। आनः सोमसहो जुवो रूपन्न वर्चसे भरा सुष्वाणो देववीतये। अर्षा सोमद्युमत्तमोऽभिद्रोणानिरोरुवत् सीदञ्छेनो नयो निमा। अप्सा इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमो अर्षति विष्णवे। इषन्तोकाय नो दधदस्मभ्यं सोमविश्वतः आपवस्वसहस्रिणम्। ये सोमासः परावति ये अर्वावति सुन्वरे ये वादशर्यणावति य आर्जीकेषु कृत्वसु ये मध्ये पस्त्यानां ये वाजनेषु पञ्चसु तेनो वृष्टिं दिवस्परिपवन्तामासु वीर्यं। सुवाना देवास इन्दवः पवते हर्यतो हरिर्गृणानो जमदग्निना। हिन्वानो गोरधित्वचि प्रशुक्रासो वयोजुवो हिन्वानासो न सप्तयः श्रीणाना अप्सुमृञ्जत। तन्त्वा सुतेष्वाभुवो हिन्विरे देवतातये सपवस्वानया रुचा। आते दक्षं मयो भुवं वह्निमद्यावृणीमहे पान्तमापुरुस्पृहम्। आमन्द्रमावरेण्यमा विप्रमामनीषिणम् पान्तमापुरुस्पृहम्। आरयिमासु चेतुनमासु क्रतो तनूष्वा पान्तमापुरुस्पृहम्। पवस्व विश्वचर्षणेभिविश्वानि काव्या सखा सखिभ्य ईड्यः। ताभ्यां विश्वस्य राजसि ये पवमानधामनि प्रतीची सोमतस्थतुः। परिधामानि यानि ते त्वं सोमासि विश्वतः पवमान ऋतुभिः कवे। पवस्व जनयन्निषोभिविश्वानि वार्या सखा सखिभ्य ऊतये। तव शुक्रासो अर्चयो दिवस्पृष्ठे वितन्वते पवित्रं सोमधामभिः। तवे मे सप्तसिन्धवः प्रशिषं सोमशिस्रते तुभ्यं धावन्ति धेनवः। प्रसोमया हि धारया सुत इन्द्राय मत्सरः दधानो अक्षितिश्रवः समुत्वाधीभिरस्वरन् हिन्वतीः सप्तजामयः विप्रमाजा विवस्वतः मृजन्ति त्वा समग्रुवो व्येजीरावधिष्वणि रेभो यदज्य सेवने पवमानस्य ते कवेवाजिन्सर्गा असृक्षदा अर्वन्तो न श्रवस्य वः अच्छाकोशं मधुश्च्युतमसृग्रं वारे अव्यये अवावसन्दधीतयः अच्छा समुद्रमिन्दवोस्तङ्गावो न धेनवः अग्मन्नृतस्य योनिमा प्रण इन्दो महेरण आपो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे अस्य ते सख्ये वयमियक्षन्तस्त्वोतयः इन्दो सखित्वमुष्मसि आपवस्वगविष्टये महे सोमनृचक्षसे एन्द्रस्य जठरे विशा महां असि सोमज्येष्ठ उग्राणामिन्द ओजिष्ठः युध्वासञ्छश्वज्जिगेथ य उग्रेभ्यश्चिदोजीयाञ्छूरेभ्यश्चिच्छूरतरः भूरिदाभ्यश्चिन्मंहीयान् त्वं सोमसूर एष स्तोकस्य साता तनूनाम् वृणीमहे सख्याय वृणीमहे युज्याय अग्न आयूंषि पवस आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुनाम् अग्निरर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागयम् अग्ने पवस्वस्वपा अस्मे वर्चः सुवीर्यम् दधद्रयिं मयि पोषम् पवमानो अतिश्रिधोऽभ्यर्षति सुष्ठुतिम् सूरो न विश्वदर्शतः समर्मृजान आयुभिः प्रयस्वान् प्रयसे हितः इन्दुरत्यो विचक्षणः पवमान ऋतं बृहच्छुक्रं ज्योतिरजीजनत् कृष्णातमांसि जङ्घनत् पवमानस्य जङ्घ्नतो हरेश्चन्द्रा अधृक्षता जीरा अजिरशोचिषः पवमानो रथीतमः शुभ्रेभिः शुभ्रशस्तमः हरिश्चन्द्रो मरुद्गणः पवमानो व्यश्नवद्रश्मिभिर्वाजसातमः तदत्स्तोत्रे सुवीर्यम् प्रसुवान इन्दुरक्षाः पवित्रमत्यव्ययम् पुनान इन्दुरिन्द्रमा एष सोमो अधित्वचिगवाङ्क्रीळत्यद्रिभिः इन्द्रं मदाय जोहुवत् यस्य ते द्युम्नवत्पयः पवमानाभृतं दिवः तेन नो मृळजीवसे त्वं सोमासिधारयुर्मन्द्र ओजिष्ठो अध्वरे पवस्वमं हयद्रयिः त्वं सुतो नृमादनो दधन्वान्मत्सरिन्दमः इन्द्राय सूरिरन्धसा त्वं सुष्वाणो अद्रिभिरभ्यर्षकनिक्रदत् द्युमन्तं शुष्ममुत्तमम् इन्दुर्हिन्वानो अर्षति तिरोवाराण्यव्यया हरिर्वाजमचिक्रदत् इन्दो व्यव्यमर्षसि विस्रवांसि विसौभगा विवाजान् सोमगोमतः आन इन्दोशतग्विनौ रयिङ्गोमन्तमश्विनम् भरा सोमसहस्रिणम् पवमानास इन्दवस्तिरः पवित्रमाशवः इन्द्रञ्यामेभिराशता ककुहः सोम्यो रस इन्दुरिन्द्राय पूर्व्यः ककुहः सोम्यो रस इन्दुरिन्द्राय पूर्व्यः आयुः पवद आयवे हिन्वन्ति सूरमुस्रयः पवमानं मधुश्च्युतम् अभिगिरा समस्वरन् अवितानो अजाश्वः पूषायामनि यामनि आभक्षत्कन्यासुनः अयं सोमः कपर्दिने घृतन्न पवते मधु आभक्षत्कन्यासुनः अयन्त आघृणे सुतो घृतन्न पवते शुचि आभक्षत्कन्यासुनः वाचो जन्तुः कवीनां पवस्व सोमधारया देवेषु रत्नधा असि आकलशेषु धावति श्येनो वर्म विगाहते अभिद्रोणाकनिक्रदत् परिप्रसोमते रसो सरजि कलशे सुतः श्येनो न तक्तो अर्षति पवस्व सोममन्दयन्निन्द्राय मधुमत्तमः असृग्रं देववीतये वाजयन्तो रथा इव ते सुतासो मदिन्दमाः शुक्रा वायुमसृक्षता ग्राव्णातुन्नो अभिष्टुतः पवित्रं सोमगच्छसि ददत्स्तोत्रे सुवीर्यम् एष तुन्नो अभिष्टुतः पवित्रमतिगाहते रक्षोहावारमव्ययम् यदन्ति यच्च दूरके भयं विन्दति मामिह पवमानवितज्जहि पवमानस्सो अद्यनः पवित्रेण विचर्षणिः यः पोता स पुनातुनः यत्ते पवित्रमर्चिष्यग्ने विततमन्तरा ब्रह्म तेन पुनीहिनः यत्ते पवित्रमर्चिवदग्ने तेन पुनीहिनः ब्रह्म सवैः पुनीहिनः उभाभ्यां देव सवितः पवित्रेण सवेन च। मां पुनीहि विश्वतः। त्रिभिष्ट्वन्देव सवितर्वर्षिष्ठैः सोमधामभिः अग्ने दक्षैः पुनीहिनः। पुनन्तु मां देव जनाः पुनन्तु वसवो धिया। विश्वे देवाः पुनीतमाजातवेदः पुनीहि मा। प्रप्यायस्व प्रस्यन्दस्व सोम विश्वेभिरंशुभिः देवेभ्य उत्तमं हविः। उपप्रियं पनिप्नतं युवानमाहुतिवृधम् अगन्म बिभ्रतो नमः। अलाय्यस्य परशुर्ननाशतमापवस्वदेव सोम आखुञ्चि देवदेव सोम। यः पावमानीरध्येत्यऋषिभिः संहृतं रसम् सर्वं सपूतमश्नाति स्वदितं मातरिश्वना। पावमानीर्यो अध्येत्यऋषिभिः संहृतं रसम् तस्मै सरस्वती दुहे क्षीरं सर्पिर्मधूदकम्। ॐ। ॐ पावमानी स्वस्त्ययनी सुदुघा हि घृतश्च्युतः ऋषिभिः संभृतो रसो ब्राह्मणेष्वमृतं हितम्। पावमानीर्दिशन्तु न इमं लोकमथो अमुम् कामान् समर्धयन्तु नो देवीर्देवैः समाहिताः। येन देवाः पवित्रेणात्मानं पुनते सदा। तेन सहस्रधारेण पावमान्यः पुनन्तु माम्। प्राजापत्यं पवित्रं शतोद्यामं हिरण्मयम् तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे। इन्द्रः पुनीति सहमा पुनातु सोमस्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु मा जातवेदामूर्जयन्त्या पुनातु। ऋषयस्तु तपस्ते पुः सर्वे स्वर्गजिगीषवः। तपसस्तपसो क्रियन्तु पावमानीर्चोब्रवीत्। यन्मे गर्भे वसतः पापमुग्रं यज्जायमानस्य च किञ्चिदन्यत् जातस्य च यच्चापि च वर्धतो मे तत्पावमानीभिरहं पुनामि। माता पित्रोर्यन्न कृतं वचो मे यत्स्थावरं जङ्गममा बभूव। विश्वस्य तत्प्रहृषितं वचो मे तत्पावमानीभिरहं पुनामि। गोघ्नात्तस्करत्वात् स्त्रीवधाद्यच्च किल्बिषम् पापकञ्च चरणेभ्यस्तत्पावमानीभिरहं पुनामि। ब्रह्मवधात् सुरापानात् स्वर्णस्तेयाद्वृषलिगमनमैथुनसङ्गमात् गुरोर्दाराधिगमनाच्च तत्पावमानीभिरहं पुनामि। बालघ्नान्मातृपितृवधात् भूमितस्करात् सर्ववर्णगमनमैथुनसङ्गमात् पापेभ्यश्च प्रतिग्रहात् सद्यः प्रहरति सर्वदुष्कृतं तत्पावमानीभिरहं पुनामि। क्रयविक्रयाद्योनिदोषाद्भक्षाद्भोज्यात् प्रतिग्रहात् असम्भोजनाच्चापि नृशंसं तत्पावमानीभिरहं पुनामि। दुर्यष्टं दुरधीतं पापं यच्चाज्ञानतो कृतम् अयाचिताश्चासंयाज्यास्तत्पावमानीभिरहं पुनामि। अमन्त्रमन्नं यत्किञ्चिद्धूयते च हुताशने संवत्सरकृतं पापं तत्पावमानीभिरहं पुनामि। ऋतस्य यो न यो मृतस्य धाम विश्वा देवेभ्यः पुण्यगन्धाः तान आपः प्रवहन्तु पापं शुद्धा गच्छामि सुकृतामुलोकम् तत्पावमानीभिरहं पुनामि। पावमानी स्वस्त्ययनीर्याभिर्गच्छति नान्दनम् पुण्यांश्च भक्षान् भक्षयत्यमृतत्वं च गच्छति। पावमानीः पितॄन् देवान् ध्यायेद्यश्च सरस्वतीं पितॄंस्तस्योपवरते तत्क्षीरं सर्पिर्मधूदकम्। पावमानं परं ब्रह्म शुक्रं ज्योतिः सनातनम् ऋषींस्तस्योपतिष्ठे तत्क्षीरं सर्पिर्मधूदकम्। पावमानं परं ब्रह्म ये पठन्ति मनीषिणः। सप्तजन्म भवेद्विप्रो धनाढ्यो वेदपारगः। दशोत्तराण्यऋचांश्चैव पावमानी शतानि षट्। एतज्जुह्वञ्जपेन्मन्त्रं घोरमृत्युभयं हरेत्। एतत्पुण्यं पापहरं रोगमृत्युभयापहं। पठतां शृण्वतां चैव ददाति परमां गतिम्। ॐ न तमंहो न दुरितं देवासो अष्टमर्त्यं सजोषसोऽयमर्यमा मित्रो नयन्ति वरुणो अतिद्विषः। तद्धि वयं वृणीमहे वरुणमित्रार्यमन् येना निरंहसो यूयं पाथनेथा च मर्त्यमतिद्विषः। ते नूनं नोऽयमूतये वरुणो मित्रो अर्यमा नयिष्ठा उनो नेषणि परिशिष्ठा उनः पर्षण्यतिद्विषः। यूयं विश्वं परिपाथ वरुणो मित्रो अर्यमा युष्माकं शर्मणि प्रिये स्याम सुप्रणीतयोतिद्विषः। आदित्यासो अतिश्रिधो वरुणो मित्रो अर्यमा उग्रं मरुद्भिः रुद्रं हुवेमेन्द्रमग्निं स्वस्तयेति द्विषः। नेतार ऊषुणस्तिरो वरुणो मित्रो अर्यमा अतिविश्वानि दुरिता राजानश्चर्षणीनामतिद्विषः। शुनमस्मभ्यमूतये वरुणो मित्रो अर्यमा शर्म यच्छन्तु सप्रथ आदित्यासो यदीमहे अतिद्विषः। यथा हत्यद्वसवो गौर्यञ्चित्पदिशिताममुञ्चताय जत्राः। एवोष्वा अस्मन्मुञ्चताव्यंहः प्रतार्यग्ने प्रतरन्न आयुः। ॐ इति वा इति मे मनोगामश्वं सनुयामिति कुवित्सोमस्यापामिति प्रवाता इव दोधत उन्मा पीता अयंसत कुवित्सोमस्यापामिति उन्मा पीता अयंसत रथमश्वा इवाशवः कुवित्सोमस्यापामिति उपमामतिरस्थितवाश्रापुत्रमिव प्रियं कुवित्सोमस्यापामिति अहन्तष्टेव वन्धुरं वर्यचामि हृदा मतिं कुवित्सोमस्यापामिति न हि मे अक्षिपच्चनाच्छान्सुः पञ्चकृष्टयः कुवित्सोमस्यापामिति न हि मे रोदसी उभे अन्यं पक्षं च न प्रति कुवित्सोमस्यापामिति अभिद्यां महिना भुवमभीमां पृथिवीं महीं कुवित्सोमस्यापामिति हन्ताहं पृथिवीमिमान्निदधानी हवे हवा कुवित्सोमस्यापामिति ओषमित्पृथिवीमहं जङ्घनानी हवे हवा कुवित्सोमस्यापामिति दिवि मे अन्यः पक्षोऽधो अन्यमचीकृषं कुवित्सोमस्यापामिति अहमस्मि महामहोऽभिनभ्यमुदीषितः कुवित्सोमस्यापामिति गृहो याम्यरङ्कृतो देवेभ्यो हव्यवाहनः कुवित्सोमस्यापामिति। ॐ ॐ अस्य वामस्य पलितस्य होतुस्तस्य भ्राता मध्यमो अस्त्यश्नः तृतीयो भ्राता घृतपृष्ठो अस्यात्रा पश्यं विस्पतिं सप्तपुत्रम् सप्तयुञ्जन्ति रथमेकचक्रमेको अश्वो वहति सप्तनामा त्रिनाभिचक्रमजरमनरवं यत्रेमा विश्वा भुवनाधितस्थुः इमौ रथमधिये सप्ततस्थुः सप्तचक्रं सप्तवहन्त्यश्वाः सप्तस्वसारो अभिसन्नवन्दे यत्र गवान्निहिता सप्तनामा को ददर्श प्रथमं जायमानमस्थन्वन्तं यदनस्था बिभर्ति भूम्या असुरसृगात्मा क्व स्वित्को विद्वांसमुपगात् प्रष्टुमेतत् पाकः पृच्छामि मनसा विजानन् देवानामेना निहिता पदानि। वत्से बष्कयेधि सप्ततन्तून्वितत्निरे कवय ओतवा उ अचिकित्वाञ्चिकितुषश्चिदत्र कवीन् पृच्छामि विद्मनेन विद्वान्। वियस्तस्तम्भषळिमारजांस्यजस्य रूपे किमपि स्विदेकम् इह ब्रवीतु य ईमङ्गवेदास्य वामस्य निहितं पदं वेः। शीर्ष्णः क्षीरं दुहरते गावो अस्य वव्रिं वसाना उदकं पदापुः। माता पितरमृत आबभाजधीत्यग्रे मनसा संहि जग्मे सा बीभत्स्वर्गर्भरसा निविद्धा नमस्वन्त इदुपवागमीयुः। युक्ता मातासीद्धुरि दक्षिणाया अतिष्ठद्गर्भो वृजनेष्वन्तः। अमीमे द्वत्सो अनुगामपश्यद्विश्वरूप्यन् त्रिषु योजनेषु। तिस्रो मातॄस्त्रीन् पितॄन् बिभ्रदेक ऊर्ध्वस्तस्थौ नेमवग्लापयन्ति। मन्त्रयन्ते दिवो अमुष्य पृष्ठे विश्वविदं वाचमविश्वमिन्वाम्। द्वादशारन्नहि तज्जराय वरवर्ति चक्रं परिद्यामृतस्य। आपुत्रा अग्ने मिथुनासो अत्र 720 तस्थुः। पञ्चपादं पितरं द्वादशाकृतिं दिव आहुः परे अर्धे पुरीषिणम्। अथे मे अन्य उपरे विचक्षणौ सप्तचक्रे षळर आहुरर्पितम्। पञ्चारे चक्रे परिवर्तमाने तस्मिन्नातस्थुर्भुवनानि विश्वा। तस्य नाक्षस्तप्यते भूरिभारः सनादेव न शीर्यते सनाभिः। सनेमि चक्रमजरं विवावृत उत्तानायां दशयुक्ता वहन्ति। सूर्यस्य चक्षुरजसैत्यावृतं तस्मिन्नार्पिता भुवनानि विश्वा। सा कञ्जानां सप्तथमाहुरेकजं षळिद्यमार्षयो देवजा इति। तेषामिष्टानि विहितानि धामशस्थात्रेरेजन्ते विकृतानि रूपशः। स्त्रियः सतीस्तां उमे पुंस आहुः पश्य दक्षण्वान्न विचेतदन्धः। कविर्यः पुत्रः स ईमाचिकेतयस्ताविजानात् स पितुष्पिता सत्। अवः परेण पर एनावरेण पदा वत्सं बिभ्रती गौरुदस्थात्। सा कद्रीचीकं स्विदर्धं परागात् क्व स्वित्सूते न हि यूथे अन्तः। अवः परेण पितरं यो अस्यानुवेद पर एनावरेण। कवीयमानः क इह प्रवोचद्देवं मनः कुतो अधिप्रजातम्। ये अर्वाञ्चस्तां उपराच आहुर्ये पराञ्चस्तां उ अर्वाच आहुः। इन्द्रश्चया चक्रथुः सोमतानि धुरान युक्ता रजसो वहन्ति। द्वासु पर्णा सयुजा सखाया समानं वृक्षं परिषस्वजाते। तयोरन्यः पिप्पलं स्वाद्वत्यनश्नन्नन्यो अभिचाकशीति। यत्रासु पर्णा अमृतस्य भागमनिमेषं विदधाभिस्वरन्ति। इनो विश्वस्य भुवनस्य गोपाः समाधीरः पाकमत्रा विवेश। यस्मिन् वृक्षे मध्वदः सुपर्णानि विशन्ते सुवते चाधिविश्वे। तस्येदाहुः पिप्पलं स्वाद्वग्रे तन्नोन्न सद्यः पितरन्न वेद। यद्गायत्रे अधिगायत्रमाहि तन्त्रैष्टुभाद्वात्रैष्टुभन्निरतक्षता। यद्वा जगज्जगत्याहितं पदं य इत्तद्विदुस्ते अमृतत्वमानशुः। गायत्रेण प्रतिमिमीते अर्कमर्केण सामत्रैष्टुभेन वाकम्। वाकेन वाकं द्विपदा चतुष्पदाक्षरेण मिमते सप्तवाणीः। जगता सिन्धुं दिव्यस्तभायद्रथन्तरे सूर्यं पर्यपश्यत्। गायत्रस्य समिधस्तिस्र आहुस्ततो मह्ना प्ररिरिचे महित्वा। उपह्वये सुदुघां धेनुमेतां सुहस्तो गोधुगुतदोहदेनां। श्रेष्ठं सवं सविता सा विषन्नो भीद्धो घर्मस्तदुषु प्रवोचम्। हिङ्गृण्वती वसुपत्नी वसूनां वत्समिच्छन्ती मनसाभ्यागात्। दुहामश्विभ्यां पयो अग्नेयं सा वर्धतां महते सौभगाय। गौरमी मेदनुवत्सं मिषन्तं मूर्धानं हिङ्गकृणोन्मातवा उ सृक्वाणङ्घर्ममभिवावशानामिमातिमायुं पयते पयोभिः। अयं सशिङ्क्ते येन गौरभीवृतामिमातिमायुन्ध्वसनावधिश्रिता। सा चित्तिभिर्निः चकारमर्त्यं विद्युद्भवन्ती प्रतिवौरिमोहता। अनच्छये तुरगातु जीवमेजध्रुवं मध्य आपस्त्यानाम्। जीवो मृतस्य चरति स्वधाभिरमर्त्यो मर्त्येनाशयोनिः। अपश्यं गोपामनिपद्यमानमा च परा च पथिभिश्चरन्तम्। स सध्रीचीः स विषूचीर्वसानावरीवर्ति भुवनेष्वन्तः। य ईञ्चकारनसो अस्य वेद य ईं ददर्श हिरुगिन्नु तस्मात्। समातुर्यो नापरिवीतो अन्तर्बहु प्रजा निरृतिमा विवेश। द्यौर्मे पिता जनिता नाभिरत्र बन्धुर्मे माता पृथिवी महीयम्। उत्तानयोश्चम्वोर्यो निरन्तरत्रा पिता दुहितुर्गर्भमाधात्। पृच्छामि त्वा परमन्दं पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः। पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः परमं व्योम। इयं वेदिः परो अन्तः पृथिव्या अयं यज्ञो भुवनस्य नाभिः। अयं सोमो वृष्णो अश्वस्य रेतो ब्रह्मायं वाचः परमं व्योम। सप्तार्धगर्भा भुवनस्य रेतो विष्णोस्तिष्ठन्ति प्रदिशा विधर्मणि। ते धीतिभिर्मनसा ते विपश्चितः परिभुवः परिभवन्ति विश्वतः। न विजानामि यदि वेदमस्मि निन्यः सन्नद्धो मनसा चरामि। यदा मागन् प्रथमजा ऋतस्यादिद्वाचो अश्नुवे भागमस्याः। अपां प्राङेति स्वधया गृभीतो मर्त्यो मर्त्येनाशयोनिः। ता शश्वन्ता विषूचीना वियन्तान्या अन्यं चिक्युर्ननिचिक्युरन्यम्। ऋचो अक्षरे परमे व्योमन्यस्मिन् देवा अधिविश्वे निषेदुः। यस्तन्न वेद किमृचा करिष्यति य इत्तद्विदुस्त इमे समासते। सूयवसाद्भगवती हि भूया अथो वयं भगवन्तस्याम। अद्धितृणमघ्न्ये विश्वदानीं पिब शुद्धमुदकमाचरन्ति। गौरीर्मिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी। अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्। तस्याः समुद्रा अधिविक्षरन्ति तेन जीवन्ति प्रदिशश्च तस्रः। ततः क्षरत्यक्षरं तद्विश्वमुपजीवति। शकमयं धूममारादपश्यं विषूवता पर एनावरेण। उक्षाणं वृष्णिमपचन्द वीरास्तानि धर्माणि प्रथमान्यासन्। त्रयः केशिन ऋतुधा विचक्षते संवत्सरे वपत एक एषाम्। विश्वमेको अभिचष्टे शचीभिर्ध्राजिरेकस्य ददृशेन रूपम्। चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः। गुहात्रीणि निहितानेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति। इन्द्रं मित्रं वरुणमग्निमाहुरथो दिव्यः स सुपर्णो गरुत्मान्। एकं सद्विप्रा बहुधा वदन्त्यग्नियमं मातरिश्वानमाहुः। कृष्णं नियानं हरयः सुपर्णा अपोवसानादिवमुत्पतन्ति। त आववृत्रं सदनादृतस्यादिद्घृतेन पृथिवी व्युद्यते। द्वादश प्रधयश्चक्रमेकं त्रीणि नभ्यानिक उतच्चिकेत। तस्मिन् साकन्त्रिशतानशङ्कवोऽर्पिताः षष्टिर्न चला चलासः। यस्ते स्तनस्य शयो योमयो भूर्येन विश्वा पुष्यसि वार्याणि। यो रत्नधावसु विद्यः सुदत्रः सरस्वति तमिह धातवेकः। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्। ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। समानमेतदुदकमुच्चैत्यवचाहभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नयः। दिव्यं सुपर्णं वायसं बृहन्तमपाङ्गर्भं दर्शतमोषधीनाम्। अभीपतो वृष्टिभिस्तर्पयन्तं सरस्वन्तमवसे जोहवीमि। ॐ ॐ विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजांसि। यो अस्कभायदुत्तरं सधस्थं विचक्रमाणस्त्रेधोरुगायः। प्रतद्विष्णुस्तवते वीर्येण मृगो न भीमः कुचरो गिरिष्ठाः। यस्योरुषु त्रिषु विक्रमणेष्वधिक्षियन्ति भुवनानि विश्वा। प्रविष्णवे शूषमे तुमन्मगिरिक्षित उरुगायाय वृष्णे। य इदं दीर्घं प्रयतं सधस्थमेको विममे त्रिभिरित्पदेभिः। यस्य त्रिपूर्णामधुना पदान्यक्षीयमाणा स्वधया मदन्ति। य उत्त्रिधातु पृथिवीमुतद्यामेको दाधार भुवनानि विश्वा। तदस्य प्रियमभिपाथो अस्यान्नरो यत्र देवयवो मदन्ति। उरुक्रमस्य स हि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः। तावां वास्तून्युष्मसि गमध्यै यत्र गावो भूरिशृङ्गा अयासः। अत्राहतदुरुगायस्य वृष्णः परमं पदमवभाति भूरि। प्रवः पान्तमन्धसो धियायते महेशूराय विष्णवे चार्चत। यासानुनि पर्वतानामदाभ्यामहस्तस्थतुरर्वतेव साधुना। त्वेषमित्था समरणं शिमीव तोरिन्द्रा विष्णो सुतपावामुरुष्यति। यामर्त्याय प्रतिधीयमानमित्कृशानोरस्तुरसनामुरुष्यथः। ता ईं वर्धन्ति मह्यस्य पौंस्यन्निमातरा नयति रेतसे भुजे। दधाति पुत्रो वरं परं पितुर्नाम तृतीयमधिरोचने दिवः। तत्तदिदस्य पौंस्यं गृणीमसीनस्य त्रातुरवृकस्य मीढुषः। यः पार्थिवानि त्रिभिरिद्विगामभिरुरुक्रमिष्टोरुगायाय जीवसे। द्वे इदस्य क्रमणे स्वर्दृशो भिक्षायमर्त्यो भुरण्यति। तृतीयमस्य न किरादधर्षति वयश्च न पतयन्तः पतत्रिणः। चतुर्भिः साकन्नवतिं च नामभिश्चक्रन्न वृत्तं व्यतीरवीविपत। बृहच्छरीरो विमिमान ऋक्वभिर्युवा कुमारः प्रत्येत्याहवम्। भवामित्रो न सेव्यो घृतासुतिर्विभूतद्युम्न एव या उसप्रथा। अधा ते विष्णो विदुषा चिदर्ध्यस्तोमो यज्ञश्चराध्यो हविष्मता। यः पूर्व्याय वेधसे नवीयसे सुमज्जानये विष्णवे ददाशति। यो जातमस्य महतो महिब्रवत्से दुःश्रवोभिर्युज्यञ्चिदभ्यसत। तमुस्तोतारः पूर्व्यं यथा विद ऋतस्य गर्भं जनुषापि परतना। आस्य जानन्तो नाम चिद्विवक्तनमहस्ते विष्णो सुमतिं भजामहे। तमस्य राजा वरुणस्तमश्विना क्रतुं सचन्दमारुतस्य वेधसः। दाधार दक्षमुत्तममहर्विदं व्रजं च विष्णुः सखिवाँ अपोर्णुते। आयो विवाय सचथाय दैव्य इन्द्राय विष्णुः सुकृते सुकृत्तरः। वेधा अजिन्वत्रिषधस्थ आर्यमृतस्य भागे यजमानमाभजत। तव श्रिये मरुतो मर्जयन्त रुद्रयत्ते जनिमचारुचित्रम्। पदं यद्विष्णोरुपमन्निधायितेन पासि गुह्यन्नाम गोनाम्। संवाङ्कर्मणा समिषा हिनोमीन्द्रा विष्णो अपसस्पारे अस्या। जुषेथां यज्ञं द्रविणं च धत्तमरिष्टैर्नः पथिभिः पारयन्ता। या विश्वासाञ्जनितारामतीनामिन्द्रा विष्णो कलशा सोमधाना। प्रवाङ्गिरश्यस्यमाना अवन्तु प्रस्तोमासो गीयमानासो अर्कैः। इन्द्रा विष्णो मदवती मदानामा सोमं या तन्द्रविणो दधाना। संवामञ्जन्त्वक्तुभिर्मतीनां संस्तोमासस्यमानास उक्थैः। आवामश्वासो अभिमातिषाह इन्द्रा विष्णु सधमादो वहन्तु। जुषेथां विश्वाहवनामतीनामुपब्रह्माणि शृणुतं गिरो मे। इन्द्रा विष्णु तत्पनयायं वां सोमस्य मद उरुचक्रमाथे। अकृणुतमन्तरिक्षं वरीयो प्रथतं जीवसे नो रजांसि। इन्द्रा विष्णु हविषा वावृधानाग्राद्वाना नमसा रातहव्या। घृतासुती द्रविणं धत्तमस्मे समुद्रस्थः कलशः सोमधानः। इन्द्रा विष्णु पिबतं मध्वो अस्य सोमस्य दस्रा जठरं वृणेधाम्। आवामन्धांसि मदिराण्यग्मन्नुपब्रह्माणि शृणुतं हवं मे। उभा जिज्ञथुर्न पराजयेथेन पराजिज्ञे कतरश्च नैनोः। इन्द्रश्च विष्णो यदपस्पृधेथां त्रेधा सहस्रं वितदैरयेथाम्। परो मात्रया तन्वा वृधाननते महित्वमन्वश्नुवन्ति। उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से। न ते विष्णो जायमानो न जातो देवमहिम्नः परमन्दमाप। उदस्तभ्नानाकमृष्वं बृहन्तं दाधर्थप्राचीं ककुभं पृथिव्याः। इरावती धेनुमतीः भूतं सूयवसिनी मनुषे दशस्या। व्यस्तभ्ना रोदसी विष्णवेते दाधरथपृथिवीमभितो मयूखैः। उरुं यज्ञाय चक्रथुर्लोकं जनयन्ता सूर्यमुषासमग्निं। दासस्य चिद्वृषशिप्रस्य माया जघ्नथुर्नरा प्रतनाज्येषु। इन्द्रा विष्णो दृंहिताः शम्बरस्य नवपुरो नवतिं च श्नथिष्टं। शतं वर्चिनः सहस्रं च साकं हथो अप्रत्यसुरस्य वीरान्। इयं मनीषा बृहती बृहन्तोरुक्रमा तवसा वर्धयन्ती। ररेवां स्तोमं विदथेषु विष्णो पिन्वतमिषो वृजनेष्विन्द्र। वषट्ते विष्णवास आकृणोमि तन्मे जुषस्व शिपिविष्टहव्यम्। वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पात स्वस्तिभिः सदा नः। नू मरुतो दयते सनिष्यन्यो विष्णव उरुगायाय दाशत। प्रयः सत्रा चा मनसा यजात एतावन्तन्नर्यमा विवासात्। त्वं विष्णो सुमतिं विश्वजन्यामप्रयुतामेव यावो मतिन्दाः। परचो यथा नः सुवितस्य भूरेरश्वावतः पुरुश्चन्द्रस्य रायः। त्रिर्देवः पृथिवीमेष एतां विचक्रमे शतर्चसं महित्वा। प्रविष्णुरस्तु तव सस्तवीयान् त्वेषं ह्यस्य स्थविरस्य नाम। विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषे दशस्यन्। ध्रुवासो अस्य कीरयोजनास उरुक्षितिं सुजनिमाचकार। प्रतत्ते अद्य शिपिविष्टनामार्यशंसामि वयुनानि विद्वान्। तन्द्वा गृणामि तव समतव्यान् क्षयन्तमस्य रजसः पराके। किमित्ते विष्णो परिचक्ष्यं भूत्प्रयद्ववक्षे शिपिविष्टो अस्मि। मा वर्पो अस्मदपगूह एतद्यदन्यरूपः समिथे बभूथ। वषट्ते विष्णवास आकृणोमि तन्मे जुषस्व शिपिविष्टहव्यम्। वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पात स्वस्तिभिः सदा नः। अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम्। समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः। अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे। इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः। दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्यत्परमं पदम्। ॐ शतधारमुत्समक्षीयमाणं विपश्चितं पितरं वक्त्वानां मेळिं मदन्तं पित्रोरुपस्थेतं रोदसी पिपृतं सत्यवाचम्। रुचो अक्षरे परमे व्योमन्यस्मिन् देवा अधिविश्वे निषेदुः। यस्तन्न वेद किमृचा करिष्यति य इत्तद्विदुस्त इमे समासते। तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे। नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः। नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि। शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु। शिवादिशः प्रदिश उद्दिशो न आपो विद्युतः परिपान्तु। सर्वतः शान्तिः शान्तिः शान्तिः। ॐ तत्सद्ब्रह्मार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षम्यतां परमेश्वर। इति विद्यातपोयो निरयो निर्विष्णुरीडितः। वाग्यज्ञेनार्चितो देवः प्रीयतां मे जनार्दनः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।